नारकाकृतश्रीनृसिंहस्तोत्रम् नारका ऊचुः ॐ नमो भगवते तस्मै केशवाय महात्मने यन्नामकीर्तनात् सद्यो नरकाग्निः प्रशाम्यति भक्तप्रियाय देवाय परस्मै हरये नमः लोकनाथाय शान्ताय यज्ञेशायादिमूर्तये प्रमेयाय नरसिंहाय ते नमः नारायणाय गुरुवे शङ्खचक्रगदाभृते वेदप्रियाय महते विक्रमाय नमो नमः वराहायप्रतर्ख्याय वेदाङ्गाय महीभृते नमोद्युतिमते नित्यं ब्राह्मण्याय नमो नमः वामनाय बहुज्ञाय वेदवेदाङ्गधारिणे बलिबन्धनदक्षाय वेदपालाय ते नमः विष्णवेसुरनाथाय व्यापिने परमात्मने चतुर्भुजाय शुद्धाय शुद्धद्रव्याय ते नमः जामदज्ञाय रामाय दुष्टक्षन्त्रान्तकारिणे रामाय रावणान्ताय नमस्तुभ्यं महात्मने अस्मानुद्धर पूतिगन्धान्नमोऽस्तु ते एते श्री নৃसिंह पुराणे अष्टमोऽध्याये नारकाकृत श्री নৃसिंह स्तोत्रं